जय श्री कृष्ण. अर्चनाताई घेताय का? हो हो. वसुदेव सुद्धा हे दुसरं शांती मंत्र लागलेलं आहे दादा. हो ना, तुम्ही म्हणा ना, मग पाठ असेल तर म्हणून वसुदेव सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं कृष्णौ वन्दे जगद्गुरुं. इथं म्हणू का आता? हो म्हणा ना. ओम भद्रं कर्णेभिः शृणुयायं देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्त्रिरैरङ्गैस्तुष्टुवांस्तुनूभिः व्यशम देवहितं यदायुः. ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्तिर्नस्ताक्षो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु. ओम शांति शांति शांति. ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम्. ऋतं वच्मि सत्यं वच्मि अवत्मामम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्वं चिन्मयः त्वमानन्दमयस्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लमेष्यति सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायति नित्यं. त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादिपूर्वमूर्चा मूर्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वम् अनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तरूपं नादसन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषि निश्चुत गायत्री छंदः गणपतिर्देवता. ओम गण गणपतये नमः. एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्. एकदन्तै चतुर्हस्तं पाशं कुशं धारिणं हृदयं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तैः पुष्पैः सुपूजितं भक्तानुकम्पिनं देवं
जगत्कारणमच्युतम् आविर्भूतञ्च सृष्टादौ प्रकृते पुरुषात्मनम् एकदन्तैः चतुर्हस्तं पाशं कुशं धारिणं हृदय च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात्मनम् एकदन्त एवं ध्यायति यो नित्यम्. यायचं आहे हे पुढलं घे बघा. खालची ओळ राहिले ते एवं एवं ध्यायति. ध्यायति नित्यं येत नाही येते. हम्म. एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो वात्यपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लंबोदराय कदंताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमो नमः. स्वप्नाताई. स्वप्नाताई अनम्यूटची रिक्वेस्ट घेता. जय श्री कृष्ण. जय श्री कृष्ण. ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचान मम शिष्य अवपश्चातात अवपुरस्तात अव उत्तरातात अवदक्षिणातात अवचोर्ध्वातात अवाधरातात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयाः त्वम् आनन्दमयस्तं ब्रह्ममयाः त्वं सच्चिदानन्दा द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं ततो जायते सर्वं जगदितं ततत्तिष्ठति सर्वं जगदितं त्वैलमेषेति सर्वं जगदितं त्वय्प्रत्येति त्वं भूमिरापो नलो निलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वा योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवोस्वरों गणादिः पूर्वमूर्छाय वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसीतं तारेण रुद्रम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तरूपं नादः संधानं संहिता संधिः शेषा गणेश विद्या गणकऋषिः निच्छ्रुत गायत्री छन्दः गणपतिर्देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमाङ्कुशधारिणं रुदं च वर्दं हस्तैर्बिभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतें च सृष्टिदो प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यसो योगिनो योगिनां वरः नमो वातप्रते नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदराय एकदन्ताय
विघ्ननाशिने शिवसूताय श्री वरदमूर्ते नमो नमः. अनिताताई पवार. जय श्री कृष्ण दादा. जय श्री कृष्ण ताई. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विन्दं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अपश्चातात् अपुरस्तात् अवुत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वयि चिन्मय त्वमानन्दमयस्त्वं ब्रह्मय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं तत्त्वो जायते सर्वै जगदिदं त्वत्तस्तिष्ठति सर्वै जगदिदं त्वयि लयमेष्यति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वायोगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वयि च सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचान्तरूपम् बिन्दुरुत्तररूपम् नादसन्धानं संहिता सन्धिः शैषा गणेश विद्या गणक ऋषिः निचृद्गायत्री छन्दः श्री महागणपतिर्देवता. ॐ गं गणपते नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तै चतुर्हस्तपाशमङ्कुशधारिणं हृदयं च वरदं हस्तैर्बिभ्राणमूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पै सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्ते सुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्ते नमो नमः. कैलाश भैया. जय श्री कृष्ण. जय श्री कृष्ण भैया. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव साक्षादात्मसि नित्यम् रिक्तं वच्यं सत्यं वच्मि अवं त्वं माम अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् आवानुचान्मवशिष्यम् अपश्चातात् अपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदर्वातात् आवाधरातात् सर्वतो मां पाहि पाहि शमन्तात. तं वाग्यस्त्यं चिन्मयः तं आनन्दमस्त्यं ब्रह्मणमः तं सच्चिदानन्दादित्योषिं तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोषि
सर्वं जगदिदं ततो जायते शौर्यं जगदिदं ततस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रतीति त्वयं भूयोरापनि लोपो नभः त्वयं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थो तस्मै नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ते नित्यं तं ब्रह्मा तं विष्णुस्त्वं रुद्रस्तं इन्द्रस्तं अग्निस्त्वं वायुस्तं सूर्यवस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरो घनादिं पूर्वमच्चारवर्णादिनं तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेङ्गरिद्धम् एतत् मनुष्यरूपं गकार पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तरूपम् नादसन्धानं संहिता संधिः शेषा गणेश विद्या गणकृषिः निचत्र गायत्री छन्दः गणपति देवता ओम गण गणपति नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदतं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वर्दं हस्तबिभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पेषु पूजितं भक्तानुकंपिनं देवै जगत्कारणमुच्यतम् आविर्भूतं च सदृष्टासु प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगो योगिनां वरः। नमो व्रातपते नमो गणोपते नमः प्रथम पते नमस्तेस्तु लंबोदराय के दंताय विघ्ननाशिने शिवसूताय श्री वरद मूर्ति नमो नमः। हेमलता दीदी। जय श्री कृष्ण भाई। जय श्री कृष्ण। ओम नमः गणेशाय नमः। ओम नमस्ते गणपते तुमेव प्रत्यक्ष तत्त्वसि तुमेव केवलं कर्तासि तुमेव केवलं धर्तासि तुमेव केवलं हर्तासि तुमेव सर्वं खलदिवं ब्रह्मासि त्वं साक्षादात्मंसि नित्यं ऋतुं बीजं सत्यं बीजं आप त्वं मां अब भक्तारम अब सोदारम अब दातारम अब धातारम अवानुचानम शिष्यम अब पश्चातात अब पुरुषातात अब उत्तरातात अब दक्षिणातात अब चौधारातात अब धारातात सर्वतं मा पाहि पाहि समातात त्वं वाग्मयः स्वचिन्मयः त्वं आनन्दमयश्च ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षः ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वतः जायते सर्वं जगदिदं त्वं तिष्ठति सर्वं जगदिदं त्वं लयमयच्छति सर्वं जगदिदं त्वं प्रत्यति त्वं भूमिरूपः नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वास्तत्रातायतीतः त्वं देहत्रातायतीतः त्वं कालत्रातायतीतः त्वं मूलाधारस्थितं त्वं मूलाधारं स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकं त्वं योगिनं ध्यायति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं त्वं ब्रह्म भूर्भुवः स्वरूप
स्वरूपम् गणादिपूर्वा गणादिपूर्वाचार्यं पन्नादि तदानान्तरम् अनुस्मारं परतरः अर्धे दुलंसितं तारणं रुद्धम् एतं मनुष्यरूपं काकारपूर्वरूपम् आकारमध्यमरूपम् अनुस्मारश्चन्तरूपम् बिन्दूतरातरूपम् नानादिक्सन्धिनां सहितं सन्धि शेषाय गणेशविद्याय गणेकऋषि निचन्द गायत्री छन्दः गणपति देवता ओम गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं द्रुतं च परदं हस्ते बिभ्राणं मशकध्वजं रक्तं लम्बोदरं सूपकर्णं रक्तवाससं रक्तगन्धानुलिप्तं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् उच्यतम्। अभिप्लुतं च श्रेष्ठत्वे प्रकृते पुरुषात् परम् एवं ध्यायते यो नित्यं स योगी योगिनं वरः। नमः प्रतप्रते नमः गणपते नमः प्रथमादिप्रते नमस्तेस्तु लंबोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। श्यामलाताई जोशी. जय श्री कृष्ण दादा. जय श्री कृष्ण ताई. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अमानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तादात् अवतरोतात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममया त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मोऽसि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं तत्तो जायते सर्वं जगदितं तत्तिष्ठति सर्वं जगदितं त्वयि लयमीशेति सर्वजगदितं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीता त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायति नित्यं त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवो स्वरो गणादीन् गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसीतं तारेण रुद्धम् एतदत्वम् अनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धान संहिता सन्धिः सैषा गणेश विद्या गणकऋषि निश्रुत गायत्री छन्दः गणपतिर्देवता ओम गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्।
एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं च हस्तै बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्ट्यादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिना वरः। नमो गणपते नमो प्रमथपते नमस्ते लंबोदराय एकदंताय विघ्ननाशिनी शिवसुताय श्रीवरदमूर्ते नमो नमः। मीनाताई महाजन. जय श्री कृष्ण दादा. जय श्री कृष्णताई. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय स्वं चिन्मयः त्वमानन्दस्मय ब्रह्ममयः त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वे जगदिदं त्वत्तो जायते सर्वे जगदिदं त्वत्तस्तिष्ठति सर्वे जगदिदं त्वयि लयमेष्यति सर्वे जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्प्रदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारणं रुद्धम् एतत्तव मनुस्वरूपं गकारं पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृत गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्ते चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतं षष्ट्यादो प्रकृते पुरुषात् परम् एवं ध्यायन्तो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमः प्रमथपतये नमस्तेस्तु लंबोदराय कंताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्ते नमो नमः। दत्तात्रेय दादा. दत्तात्रेय दादा. हो दादा. ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवदातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात्
पश्चात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयोऽसि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुव स्वरोम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलास्थितं तारेण रुद्धम् एतत्त्वमनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरत रूपम् नादसन्धानम् संयुता संधिः सैषा गणेश विद्या गणकऋषिः निच्रुत गायत्री छन्दः गणपतिर्देवता। ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुरहस्तं पाशामङ्कुशधारिणं हृदय च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्याद्वौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। मीनू दीदी। अनम्यूट की रिक्वेस्ट लीजिए। जय श्री कृष्ण। जय ओम श्री कृष्ण दीदी। ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतमाम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमव शिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वैः जगदिदं त्वत्तो जायते सर्वैः जगदिदं त्वत्तिष्ठति सर्वैः जगदिदं त्वया लयमेष्यति सर्वैः जगदिदं त्वया प्रत्येति तं भूमिरापो नलो निलो नभः त्वच्चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम्। आदिं पूर्वमुच्चार्य वरदानीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता संधिः शैषा गणेश विद्या गणकऋषिः निच्छिद्र गायत्री छन्दः गणपतिर्देवता। ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्।
एकदन्तै चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनौ वरः नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्तेस्तु लंबोदराय एकदंताय विघ्नाशिनी शिवसुताय श्री वरदमूर्तये नमो नमः। जय श्री कृष्ण दादा। जय श्री कृष्ण भैया। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षातात्मासि नित्यं ऋतं वच मे सत्यं वच मे अवत्तं मा अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अव पश्चातात् अव पुरस्तात् अव उत्तरातात् अव दक्षिणातात् अव चोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तः सृष्यति सर्वं जगदिदं त्वयैलयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नमः त्वं चत्वारि वा पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोषि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ते नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमाहस्तं ब्रह्म भूर्भुवस्वरूप गणादीन् पूर्वमुच्चाय वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्थेन्दुलसितं तारेण रुद्धमेकत्वम् अनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुत्तररूपं नादसन्धानं सहिता सन्धि सहिषा गणेश विद्याग्नि निश्चित गायत्री छंदः गणपति देवता एक दंताय ओम गं गणपतये नमः एक दंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्दन्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः च पूजितं भक्तानुकम्पिनं देवं जगत्तारमच्युतम् आयुर्भूतं च सुष्ठादौ प्रकृते पुरुषा परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लंबोदराय एकदंताय विघ्ननाशिनी शिवसुताय श्री वरदमूर्तये नमो नमः। जय श्री कृष्ण।